श्री गणेशाय नमः। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। वन्दे श्रीजगदम्बिकां सरस्वतीं वन्दे जगद्व्यापिनीं वन्दे पुस्तकधारिणीं च परमां वेदान्तसारांशकाम वन्दे ब्रह्मस्वरूपिणीं च विमलां वन्दे जगन्मातरं वन्दे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयजोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तवं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चते। इति श्रीगणेशलक्ष्मीस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये क्लौ झटति सिद्धिदं न न्यासो न च संस्कारो न होमो न च तर्पणं न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यतर्षणतः 50 ब्राह्मण भोजना विनायकैक भावना समर्चना समर्पितं प्रमोदकः प्रमोदकः प्रमोदमोदमोदकं यदर्पितं सदर्पितं न वान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृत विजातिकृत स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहं गणाधिपः त्वष्टमूर्तिरीश सुनिरीश्वर स्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जनः त्वमेवं दीक्षितः क्षितिर्निशाकर प्रभाकर शराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमाल नीलमेकदन्तं सुन्दरं गजाननं नमो गजानना मृताब्धिचन्दिरं समस्तवेदवाद सत्कला कलापमन्दिरं महन्तराय कृत्वमूर्खमाश्रितोन्दरुं परं सरत्नहेम घण्टिका निनादनुपुरस्वने मृदुङ्गतालनाद भेद साधनानुरूपतः धीमि धीमि तथोङ्ग थोङ्ग थै थै शब्दतो विनायकः शशाङ्क शेखरः प्रहृष्य नृत्यति सदा नमामि नायकैक नायकं विनायकं कलाकलापकल्पना निदानमादिपरुषं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं करम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकार कोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणक्षराक्षरः गुरोः स्तोत्रगणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धि सहिता श्रीशारदा सर्वदा स्यात्तां तत्परिचारिके किल तदा कः कामनानां कथः। इति श्रीगणेशस्तवराज स्तोत्रम्। स्मरामि देवदेवेश वक्रतुण्ड महाबलम्। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलम्। महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनम्। सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम्। रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनम्। कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनम्। पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनम्। नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनम्। धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनम्। सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभम्। सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधी नरः। षण्मास्याभ्यन्तरे चैव ऋणच्छेदो भविष्यति। इति ऋणमोचन महागणपति स्तोत्रम्। महादेव उवाच। जयस्वरूपं जयदं जयेशं जयकारणं प्रवरं जयदानां च वन्दे तमपराजितं। विश्वं विश्वेश्वरेशं च विश्वेशं विश्वकारणं विश्वाधारं च विश्वस्थं विश्वकारणकारणं विश्वरक्षाकारणं च विश्वघ्नं विश्वजं परं फलबीजं फलाधारं फलं च तत्फलप्रदं तेजस्वरूपं तेजोदं सर्वतेजस्विनावरम्। इत्येवमुक्त्वा तं नत्वा रत्नसिंहासने वरे नारायणं च सम्भाष्य उवास स तदाज्ञया। इति शम्भुकृतं स्तोत्रं यो जनः संयतः पठेत् सर्वसिद्धिर्भवेत् तस्य विजयं च पदे पदे। सततं वर्धते मित्रं धनमैश्वर्यमेव च शत्रुसैन्यं क्षयं याति दुःखानि दुरितानि च। इति श्रीकृष्णस्तोत्रम्। वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दसुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परं राधेशं राधिका प्राणवल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलस्थितं राधानुगं राधिकेष्टं राधापहृतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं। राधा राधाहृत्पथमध्ये च वसन्तं सन्ततं शुभं राधा सहचर शाश्वत राधाज्ञा परिपालकं ध्यायन्ते योगिनो योगान् सिद्धः सिद्धेश्वराश्रयं तं ध्यायत् सततं शुद्धं भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टिरादिभूतं च सर्वबीजं परात्परं योगिनग्रस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं गन्धर्वेण कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिभक्तिं हरिर्दास्यं गोलोकं च निरामयं पार्षद प्रवरत्वं च लभते नात्र संशयः। इति श्रीराधाकृष्णस्तोत्रम्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रिया घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विधुपुत्रो भुजो पुस्तकभूषणः वक्षः पातु वराङ्गच्च हृदयं रोहिणी सुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनि रोहिणे यच्छ पातुं जङ्घेऽखिलप्रदः पादो मे बोधनः पातु पातु सौम्योऽखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यशुभदं पुत्रपौत्रप्रवर्धनं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्।